वासगः क्वापि दिने कामद भगवन् गतो भवान् विपिनं सूनुभिरभिगोपानां धेनुभिरभि संवृतो लसद्देशः सन्दर्शयन् बलाय स्वैरं बृन्दावनश्रियं विमलां काण्डीरैः सह बालैः भाण्डीरकमागमो पटं क्रीडन् तावत्तावकनिधनस्पृहयालुर्गोपमूर्तिरदयालुः दैत्यप्रलम्बनामा प्रलम्बबाहुं भवन्तमापेदे जानन्नप्यविजानन्निव तेन समं निबद्धसौहार्दः वटनिकटे पटुपशुपव्याबद्धं द्वन्द्वयुद्धमारब्धाः गोपान् विभज्य तन्वन् सङ्गं बलभद्रकं भवत्कमपि त्वद्बलभीतं दैत्यं त्वद्बलगतमन्वमन्यता भगवन् कल्पितविजेतृवहने समरे परयूतकं स्वदयिततरं श्रीदामानमदत्ताः पराजितो भक्तदासतां प्रथयन् एवं बहुषु विभूमन् बालेषु वहत्सु वाक्यमानेषु रामविजितप्रलम्बो जहारतं दूरतो भवद्भीत्या त्वद्दूरं गमयन्तं तं दृष्ट्वा हलिनिविहितगरिमभरे दैत्यस्वरूपमागात् यद्रूपात् स हि बलोऽपि चकितोऽभूत् उच्चतया दैत्यतनोः त्वन्मुखमालोक्य दूरतो रामः विगतभयो दृढमुष्ट्या वृषदुष्टं सपदि पिष्टवानेनं हत्वा दानववीरं प्राप्तं बलमालिलिङ्गितप्रेम्णा तावन्मिलतोर्युवयोः शिरसि कृता पुष्पवृष्टिरमरगणैः आलम्बो भुवनानां प्रालम्बं निधनमेव मारचयन् कालं विहाय सद्यो लोलम्बरुचे हरे हरे क्लेशान् सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द।